दशकम् 86। नारायणाखिलगुरु भगवन्नमस्ते। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। श्री हरये नमः। साल्वो भैष्मी विवाहो यदुबलविजित चन्द्रचूडाद्विमानं विन्दन् सौभं समाये त्वयि वसति कुरुं स्वत्पूरिमभ्यभाक्षीत् प्रद्युम्नस्तं निरुन्धन् निखिलयदुभटैर्न्यग्रहीदुग्रवीर्यं तस्यामात्यं द्युमन्तं व्यजनि च समर सप्तविंशत्यहान्तः। तावत्त्वं रामशाली त्वरितमुपगत खण्डितप्रायसैन्यं सौभेशं तं निरुन्ध स च किल गदया शार्ङ्गमभ्रंशयत्ते मायातातं व्यहिंसीत् अभितव पुरतस्तत्त्वयाभीक्षणार्थं न्याज्ञायित्याहुरेखे ददितमवमथं व्यास एवन्यषेधीत्। क्षिप्त्वा सौभं गदाचूर्णितमुदघनिधौ मंशुसाल्वेऽपि चक्रे नोत्कृते धन्ववक्त्र प्रसभमभिपतन् नभ्यमुञ्जद्गदां ते। कौमोदक्याहतोऽसौ अपि सुकृतनितेश चैद्यवत्प्रापदैक्यं सर्वेषामेष पूर्वं त्वयि धृतमनसां मोक्षणार्थोऽवतारः। त्वय्यायातेत जाते किल कुरु सदसि द्यूतके संयताया क्रन्दन्यायाज्ञसेन्यात् स करुणमकृताश्चेलमालामनन्ताम् अन्नान्तप्राप्तशर्वां शजमुनिचकित द्रौपदी चिन्तितोऽथ प्राप्तशाकानमश्नन् मुनिगणमकृतास् तृप्तिमन्तं वनान्ते। युद्धोद्योगे तमन्त्रे मिलति सति वृतः फल्गुनेन त्वमेक कौरव्ये दत्तसैन्य करिपुरमघमो दौत्यकृत्पाण्डवार्थं भीष्मद्रोणाधिमान्ये तव खलु वचने धिक्कृते कौरवेण व्यावृण्वन् विश्वरूपं मुनिसदसि पुरीं शोभयित्वा गतो भूः। जिष्णोस्त्वं कृष्णसूत खलु समरमुखे बन्धुघाते दयालुं खिन्नं तं वीक्ष्य वीरं किमिदमयि सखे नित्य एकोऽयमात्मा। गोवध्य कोऽत्र हन्ता ददिह वदभियं प्रोग्यमय्यर्पितात्मा धर्म्यं युद्धं चरेति प्रकृतिमनयथा दर्शयन् विश्वरूपम्। भक्तो तं सेत भीष्मे तव धरणिभर क्षेपकृत्यैकसक्ते नित्यं नित्यं विबिन्धत् ययुतसमधिकं प्राप्तसाधे च पार्थे। निःशस्त्रत्वप्रतिज्ञा विजहदरिवरं धारयन् क्रोधशाली बाधावन् प्राञ्जलिं तं नतशिरसमतो वीक्ष्य मोदात भागाः। भक्तो तं सेत भीष्मे तव धरणिभर क्षेपकृत्यैकसक्ते नित्यं नित्यं विभिन्तद्ययुतसमधिकं प्राप्तसाधे च पार्थे निःशस्त्रत्वं प्रतिज्ञा विजहदरिवरं धारयन् क्रोधशाली बाधावन् प्राञ्जलिं तं नतशिरसमतो वीक्ष्य मोदात भागाः। युद्धे द्रोणस्य हस्ते तिरणभगदत् तेरितं वैष्णवास्त्रं वक्षस्यादत्तचक्रदगितरविमहा प्रार्थयत् सिन्धुराजं नागास्त्रे कर्णमुक्ते क्षितिमवनमयन् केवलं कृत्तमौलिं तत्रे तत्रापि पार्थं किमिव न हि भवान् पाण्डवानामकार्षीत्। युद्धादौ तीर्थगामी सकलु हलधरो नैमिषक्षेत्रमृच्छन् अप्रत्युत्थायिषूत क्षयकृततसुतं तत्पदे कल्पयित्वा यज्ञघ्नं बल्वलं वनिपरिधलयन् स्नाततीर्थोरणान्ते सम्प्राप्तो भीमदुर्योधनरणमशमं वीक्ष्य यातः पुरीं ते। संसुब्ध द्रौपदेय शपनहतधियं द्रौणिमेत्यत्वदुक्त्या तन्मुक्तं भ्राममस्त्रं समरुतविजयो मौलिरत्नश्च जह्रे उच्चित्यै पाण्डवानां पुनरपि च विशत् युत्तरागर्भमस्त्रे रक्षन्नङ्गुष्ठमात्र किल जठरमगाश् चक्रपाणेर्विभो त्वम्। धर्मौघं धर्मसूनोरभिदधदखिलं छन्दमृत्युः स भीष्म त्वां पश्यन् भक्तिभूम्नैव हि सपदि ययौ निष्कलब्रह्मभूयं संयाज्ञाताश्वमेधैस्त्रिभिरतिमहिधैर्धर्मजं पूर्णकामं सम्प्राप्तो द्वारकां त्वं पवनपुरपते पाहि मां सर्वरोगात्। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।